संस्कृतं नाम नास्ति मृतभाषा, नूनम् एषैव भारतस्य अभ्युदयाय स्रोतोरूपा। अतश्चैव इयं जनसामान्यानां भाषापदम् आपादनीया। घोषमिमं पौनःपुन्येन घोषयति संस्कृतप्रचाराय समर्पितसर्वस्वः संस्कृतभारती संस्थायाः अग्रणी आचार्यः चमुकृष्णशास्त्री। सरलतायाः, सात्विकतायाः, सुजनतायाश्च प्रतिमूर्तिरस्ति संस्कृतज्ञोऽयम् आचार्यः चमुकृष्णशास्त्री। नमस्कारः आचार्य चमुकृष्णशास्त्री महोदय। वार्तावलीपक्षतः सर्वप्रथमं भवतः स्वागतम् अस्तु। सममेव भवता अधुनैव यत् पद्मश्रीः इति बहुमानः अधिगतः तत्कृतेपि अस्मत्पक्षतः हार्दानि अभिनन्दनानि सन्तु। धन्यवादः। परन्तु एषः बहुमानः मम न संस्कृतभारत्याः अस्ति, अपि च संस्कृतभारत्याः तपस्या या अस्ति तस्याः अस्ति, संस्कृतभारत्याः समर्पितचित्तकार्यकर्तॄणाम् अस्ति। जाने अहं, तथापि भवानेव तत्र प्रतिनिधिभूतः, अग्रणी च अस्ति अस्याः संस्थायाः। मन्येऽहं भवान् तु संस्कृतभारती संस्थया सह संस्थापकत्वेन लग्नोऽस्ति। सविस्तरं विज्ञापयतु, का अस्ति एषा संस्था, किं चास्ति अस्याः प्रयोजनम्? सम्यक्। अहमपि एकः कार्यकर्ता आरम्भतः। यदा 1981 वर्षे कार्यस्य प्रारम्भः बेङ्गळूरुनगरे अभवत्, तदा संस्कृतेन, सरलसंस्कृतेन सम्भाषणस्य अभ्यासः कारणीयः, शिक्षणं करणीयम् इति संस्कृतसम्भाषणशिबिरद्वारा कार्यस्य आरम्भः अभवत्। संस्कृतसम्भाषण आन्दोलनम् इति कार्यस्य प्रारम्भः अभवत्। तदनन्तरं यदा कार्यं देशव्याप्तम् अभवत्, तदा एकस्य सङ्घटनस्य प्रारम्भः अभवत् 95तमे वर्षे। एवं कार्यारम्भस्य 96तमे वर्षे तस्य नामकरणम् अभवत् संस्कृतभारती इति। तदारभ्य इदानीं देशे आहत्य 3000 संस्कृतकार्यं प्रचलति। 13 देशेषु संस्कृतभारतीमाध्यमेन कार्यं प्रचलति। अर्थात् तस्य मूलप्रयोजनं तु संस्कृतसम्भाषणम् इति आसीत्। न, सम्भाषणं केवलम् एकं माध्यमं, सः एकः विषयः। मूलप्रयोजनं संस्कृतभाषा सर्वेषां भाषा भवेत्, संस्कृतवाङ्मये विद्यमानं ज्ञानं सर्वैः प्राप्येत, जाति मत पन्थ लिङ्गादिभेदं विना, भाषादिभेदं विना समग्रे देशे सर्वे जनाः संस्कृते विद्यमानं ज्ञानं प्राप्नुयुः इति तत् प्रथमप्रयोजनं। द्वितीयप्रयोजनं, संस्कृते याः उत्तमाः परम्पराः सन्ति, एताः सर्वाः उत्तमपरम्पराः पुनः उज्जीविताः भवेयुः, एतत् द्वितीयप्रयोजनं। तृतीयप्रयोजनं, संस्कृतभाषायां विद्यमानस्य ज्ञानस्य अनुवादः इतरभाषासु भवति, अतः इतरभाषासु संस्कृतवाङ्मयात् ज्ञानसङ्क्रान्तिः भवति। परन्तु इतरभाषासु विद्यमानं ज्ञानं संस्कृते अपि आगच्छेत्, अतः इतरभाषाकृतीनामपि संस्कृतानुवादः भवेत्, तत् तृतीयप्रयोजनं। किञ्च कस्याश्चिदपि भाषायाः यदि उज्जीवनम् आवश्यकं, तर्हि तस्य 6 आवश्यकताः। तया भाषया भाषितारः जनाः इति प्रथम आवश्यकता। माध्यमरूपेण तस्याः भाषायाः प्रयोगः, एवं बहुविधरूपेण माध्यमरूपेण तस्याः भाषायाः प्रयोगः इति द्वितीया आवश्यकता। समकालिकसाहित्यम् इति तृतीया आवश्यकता। पुनश्च समकालिकशब्दानां निर्माणस्य सातत्यं चतुर्थी आवश्यकता। टेक्नालजी इति यत् कथ्यते, तन्त्रांशानाम् अडाप्टेशन् इति स्वीकारस्य पञ्चमी आवश्यकता। षष्ठी आवश्यकता एषा अस्ति यत् आश्रयः इति। सप्तम आवश्यकता भवति सामाजिक इच्छाशक्तिः, समाजस्य इच्छाशक्तिः। एवं अस्माकं विचारः अस्ति संस्कृतसम्भाषणतः शास्त्रपर्यन्तम् इति। तर्हि सम्भाषणशिबिरस्य स्वरूपं कथङ्कारमस्ति? सम्भाषणशिबिरम् आरम्भे यद्यपि दिनद्वये घण्टाद्वयम् इव 10 दिनानां पाठ्यक्रमः भवति, तत्र दैनन्दिनव्यवहारस्य सामान्यमूलभूतशब्दानां वाक्यरचनानां परिचयः कार्यते, सम्भाषणमाध्यमेन कार्यते। तेन 10मे दिने तत्र शिक्षार्थी सामान्यदैनन्दिनसम्भाषणं सामान्यरूपेण कर्तुं शक्नोति। तेन तस्य
भाषापरिचयः भवति, उत्साहनिर्माणं भवति, आत्मविश्वासनिर्माणं भवति। अहमपि संस्कृतेन वक्तुं शक्नोमि इति, संस्कृतं सरलम् इति भावना भवति। संस्कृतभाषा सर्वेषां भाषा सरला अस्ति, पुनः व्यवहारभाषा भवितुम् अर्हति, अपि च भवेत्। भारतस्य उत्थानाय संस्कृतम् आवश्यकम् इति एतादृशरूपेण भावनिर्माणं करणीयं। तत् अपि महत् प्रयोजनं। संस्कृतभारत्याः शताधिककार्यक्रमाः सन्ति। उदाहरणार्थं संस्कृतबालकेन्द्रम् इति, यस्मिन् बालकेन्द्रे लघु लघु बालाः, प्राथमिकविद्यालयस्य बालाः सायङ्काले आगच्छन्ति, घण्टां यावत् तत्र तिष्ठन्ति, तत्र क्रीडामाध्यमेन, गीतमाध्यमेन, सम्भाषणमाध्यमेन भाषाभ्यासं कुर्वन्ति। क्रीडन्तः क्रीडन्तः हसन्तः हसन्तः बालाः भाषाभ्यासं कुर्वन्ति। एवम् एकवर्षाभ्यन्तरे बालाः संस्कृतेन वक्तुं शक्नुवन्ति। तत्र पुनः संस्कारः अपि भवति। बालकेन्द्रे भाषाशिक्षणमपि भवति, संस्कृतिप्रशिक्षणमपि भवति, देशस्य शिक्षणमपि भवति। संस्कृतगृहम् इति अपरः कार्यक्रमः। गृहे सर्वे गृहसदस्याः सर्वे, माता पिता पुत्रः सर्वे दिने भिन्नभिन्नसमये संस्कृतेन भाषणस्य अभ्यासस्य आरम्भं कुर्वन्ति। पत्राचारशिक्षणयोजना इति अस्ति, तत्र वर्षद्वयस्य पाठ्यक्रमः अस्ति। एवं पत्राचारमाध्यमेन संस्कृतशिक्षणयोजना, विद्यालयेषु संस्कृतमाध्यमेन पाठनीयम्, आकर्षकपद्धत्या पाठनीयं, सम्भाषणपद्धत्या पाठनीयम् इति, तदर्थं शिक्षकप्रशिक्षणयोजना, पुस्तकानां प्रकाशनम्, एवं विधाः बहुविध संस्कृतक्रीडोत्सवः इति कार्यक्रमः भवति। आधुनिकं युगं तु तन्त्रज्ञानमयं युगं कथ्यते, प्रविधिमयं युगं कथ्यते। तदर्थं किं विधीयते? अस्माकं कश्चन कार्यकर्ता एतादृशशब्दावलीनां निर्माणं कृतवान्। तत्क्षेत्रे इतोपि अधिकं कार्यं करणीयमस्ति। संस्कृतभारत्या इदानीं कतिचन क्षेत्राणि एव स्वीकृतानि। प्रथमं जनमानसपरिवर्तनं करणीयं, संस्कृतं सरलम् इति भावनिर्माणं करणीयम्, अपि च पाठनपद्धतौ परिवर्तनम् आनेतव्यं, तथैव लोकानां सार्वत्रिकरूपेण संस्कृतशिक्षणस्य। शासनिकस्तरे संस्कृतप्रचाराय किमपि करणीयमस्ति? वस्तुतः संस्कृतनिमित्तं त्रिविधप्रयत्नाः अपेक्षिताः। शासनेन करणीयाः प्रयत्नाः, संस्कृतज्ञैः करणीयाः प्रयत्नाः, सामाजिकैः करणीयाः प्रयत्नाः। सामाजिकैरपि? आमामामां। त्रयाणामपि भिन्नं भिन्नं पात्रमस्ति, परस्परपूरकपात्रमपि अस्ति। मां पृच्छति चेत् अद्य अधिकं करणीयमस्ति संस्कृतज्ञैः। वस्तुतः समाजस्य सर्वकाराणां मध्ये, शृङ्खला मध्ये संस्कृतज्ञाः सन्ति। कक्षायां सः संस्कृतशिक्षकः यदि प्रौढसंस्कृतस्य प्रयोगं करोति, कठिनसंस्कृतस्य प्रयोगं करोति, तर्हि छात्राणां मनसि संस्कृतं बहु कठिनम्। अहमेकं लघु उदाहरणं, भावः प्रायशः लक्ष्यते। अहं यदा नवमकक्षायाम् आसं छात्रः, मम विद्यालये अध्यापकद्वयमासीत्। एकः अध्यापकः गोपालः, अन्यः सत्यनारायणः। गोपालः कथं पाठयति स्म? बीजगणितं यदा पाठयति a+b होल् स्क्वाड् इस् इक्वल् टु a स्क्वाड् प्लस् b स्क्वाड् प्लस् 2ab इति श्यामपटे लिखित्वा पाठं करोति गोपालः। सत्यनारायणः तथा पाठं न करोति स्म। सः प्रथमं मौखिकरूपेण एकम् उदाहरणं वदति, इड्ली प्लस् चट्नी होल् स्क्वाड् इस् इक्वल् टु इड्ली स्क्वाड् प्लस् चट्नी स्क्वाड् प्लस् 2 इड्ली चट्नी इति। यदा सत्यनारायणः एवं पाठं करोति तदा सर्वेषाम् एतद् इड्ली चट्नी माध्यमेन पाठयति किल, बहु सरलम् इति। तद्वत् संस्कृतशिक्षणमपि सरलम् आकर्षकं करणीयं। पुनः भाषाप्रयोगः कथम् इति, सरलभाषाप्रयोगं करोतु, परिवर्तनं भवति। एवं संस्कृतशिक्षकैः अस्माभिः पाठनपद्धतिद्वारा, अस्माकं सरलभाषाव्यवहारेण, अपि च संस्कृतं कथं रोचकं कर्तुं शक्यते। यथा संस्कृतस्य विषये जनमानसपरिवर्तने वार्तावल्याः एकम् उत्तमं प्रदानमस्ति। धन्यवादः। इदानीं भारतस्य अर्धांशजनाः युवानः। मम कथनस्य तात्पर्यं, संस्कृतज्ञाः, संस्कृतशिक्षकाः वयं यदि संस्कृतं जनाकर्षकं कुर्मः, तर्हि समाजे संस्कृतविषये भावनिर्माणं भवति। जनानां संस्कृत अनुरागः अस्ति, समाजे एकः संस्कृतप्रवाहः पुनः आगमिष्यति। तत्कार्यं संस्कृतज्ञैः अस्माभिः करणीयम्। अतः इदानीं सर्वकारेण करणीयं न, संस्कृतशिक्षकैः संस्कृतज्ञैः करणीयकार्यम् अधिकं। सत्यमिदं तु। तथापि मन्ये पाठ्यक्रमे किञ्चिदपि परिवर्तनं, संस्कृतानुकूल्यम् आवश्यकम्। तत् सत्यम्। इदानीं संस्कृतपाठ्यपुस्तकानामपि परिवर्तनं करणीयं। वस्तुतः विश्वे अत्यन्तवेगेन वर्धमानभाषा संस्कृतभाषा अस्ति, समग्रविश्वे।
एक नूतना प्रगतिः। भवान् तु संस्कृतभाषायाः अथाङ्गज्ञानसागररूपः एव मया परिज्ञायते। तथा किमपि बहु शोभनः संवादः एषः सम्पन्नः। वार्तावलीपक्षतः हार्दान् धन्यवादान् व्याहरामि। धन्यवादः।